युक्ता ये भक्तास्तं पर्युपासते ये चापक्षरमव्यक्तं तेषां के योगवित्तमः। श्रीभगवानुवाच मया वेश्यो मनो ये मानित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमामतः। ये त्वक्षरमनिर्देश्यमव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं संनियमेन्द्रियग्रामं सर्वत्र समबुद्धय ते प्राप्नुवन्ति मामेव सर्वभूतहिते रतः। क्लेशोऽधिकतरस्तेषामव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यासमत्परः अनन्येनैव योगेन माध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थं मया वेशितचेतसाम्। मयैव मन आधत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मयैव अथ ऊर्ध्वं न संशय। अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय। अभ्यासेऽप्यसमर्थोऽसि मत्कर्मो परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। अथैतदभ्यसक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्याग तत्तद्गुरु यतात्मवान्। श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानाभिशिष्यते ध्यानात् कर्मफलत्यागस्तागच्छन्ति नरन्तराम्। अद्वेष्टा सर्वभूतानां मैत्री करुण एव च निर्ममो निरहङ्कारः समदुःख सुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः। मयोर्पितो मनो बुद्धिः यो मद्भक्तः समे प्रियः। यस्मान्नो द्विजते लोको लोकान्नो द्विजते च हर्षामर्षभयोर्वैरी मुक्तो यः स च मे प्रियः। अनपेक्षा शुचिर्दक्ष उदासीनो गतव्यथः सर्वारम्भ परित्यागी यो मद्भक्तः समे प्रियः। यो न हृष्यति न द्वेष्टि न शोचति न शंसति शुभाशुभ परित्यागी भक्तिमान् यः समे प्रियः। भक्तिमान् समे प्रियः। समशत्रौ च मित्रे च तथा मानापमानय शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतः स्थिरो मोतिर्भक्तिमान् मे प्रियो नरः। ये तु धर्मावुदमिदमथोक्तं पर्युपासते श्रद्धानामतपरमा भक्तास्तेति ममे प्रिया। ॐ तस्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोग नाम 12 अध्यायः। श्रीकृष्णार्पणमस्तु।